अथ श्रीसूर्यनमस्कारमन्त्रम् ध्याये सदा सवित्रिमण्डलमध्यवर्ती नारायणसरसिजासनसन्निविष्टः केयोरवान् मकरकुण्डलवान् किरीटे हारीहिरण्यमयवपुः धृतशङ्खचक्रः ॐ मित्राय नमः ॐ रवये नमः ॐ सूर्याय नमः ॐ भानवे नमः ॐ खगाय नमः ॐ पूक्खणे नमः ॐ हिरण्यगर्भाय नमः ॐ मरीचये नमः ॐ आदित्याय नमः ॐ सवित्रे नमः ॐ अर्काय नमः ॐ भास्कराय नमः ॐ मित्राय नमः ॐ रवये नमः ॐ सूर्याय नमः ॐ भानवे नमः ॐ खगाय नमः ॐ पूक्ष्णे नमः ॐ पूखणे नमः ॐ पूखणे नमः ॐ हिरण्यगर्भाय नमः ॐ मरीचये नमः ॐ आदित्याय नमः ॐ सवित्रे नमः ॐ अर्काय नमः ॐ भास्कराय नमः ॐ श्रीसवित्रिसूर्यनारायणाय नमः आदित्यस्य नमस्कारान् ये कुर्वन्ति दिने दिने आयुः प्रज्ञां बलं वीर्यं तेजस्तेषां च जायते